ऊर्ध्वमूलम् श्रीभगवानुवाच ऊर्ध्वमूलम् अधः शाखम् अश्वत्थम् प्रागुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वम् प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रबालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धिनि मनुष्यलोके यतन्तो योगिनिश्चैनं पश्यन्त्यात्मन्यवस्थितं यत्तन्तोऽप्यकृतात्मानो नैनं पश्यन्त चेतसां यथादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नो तत्तेजां विद्धि मामकम् निर्माणमोहजितशङ्कदोष अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वे विमुक्ता सुखदुःखसङ्गे गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टौ मत्तस्मृतिज्ञानमपोहनं च वेदेतकृतवेदकमेकवेद्यो वेदान्तकृतवेदविदेह चाहं श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं सितं वापि गुह्यानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। हरि ओम्।